श्रीजगदम्बिकायै नमः। अथ तृतीयस्कन्धः। अथ प्रथमोऽध्यायः। जनमेजय उवाच भगवन् भवता प्रोक्तं यज्ञम् अम्ब अभिदं महत् सा का कथं समुत्पन्ना कुत्र कस्मात् च किं गुणा कीदृशश्च मकस्तस्याः स्वरूपं कीदृशं तदा विधानं विधिवद् ब्रूहि सर्वज्ञो असि दयानिधे ब्रह्माण्डस्य तथा उत्पत्तिं वद विस्तरतः तथा यथा उक्तं यादृशं ब्रह्मन् अखिलं वेत्सि भूसुर ब्रह्मा विष्णुश्च रुद्रश्च त्रयः देवाः मया श्रुताः सृष्टिपालनसंहारकारकाः सगुणास्तु अमी स्वतन्त्राः ते महात्मानः पाराशर्य वदस्व मे अहोस्वित् परतन्त्रा आस्ते श्रोतुमिच्छामि साम्प्रतं मृत्युधर्माश्च ते न वा सच्चिदानन्दरूपिणः अधिभूत आदिभिः युक्ताः न वा दुःखैः त्रिदात्मकैः कालस्य वशगा न वा ते सुरेन्द्राः महाबलाः कथं ते वै समुत्पन्नाः कस्मादिति च संशयः हर्षशोकायुताः ते वै निद्रा आलस्य समन्विताः सप्तधातुमयाः तेषां देहाः किं वा अन्यथा मुने कैः द्रव्यैः निर्मिताः ते वै कैः गुणैः इन्द्रियैः तथा भोगश्च कीदृशः तेषां प्रमाणम् आयुषः तथा निवासस्थानम् अपि येषां विभूतिं च वदस्व मे श्रोतुमिच्छामि अहं ब्रह्मन् विस्तरेण कथामिमां व्यास उवाच दुर्गमः प्रश्नभारो अयं कृतः राजन् त्वया अधुना ब्रह्मादीनां समुत्पत्तिः कस्मात् इति महामते एतदेव मया पूर्वं पृष्टः असौ नारदो मुनिः विस्मितः प्रत्युवाच इदम् उत्थितः शृणु भूपते कस्मिंश्च समये च अहं गङ्गातीरे स्थितं मुनिम् अपश्यं नारदं शान्तं सर्वज्ञं वेदवित्तमं दृष्ट्वा अहं मुदितः भूत्वा पादयोः अपतं मुनेः तेन आज्ञप्तः समीपे अस्य संविष्टश्च वरासने श्रुत्वा कुशलवार्तां वै तम् अपृच्छं विदेहे सुतं निविष्टं जाह्नवीतीरे निर्जनसूक्ष्मबालुके मुने अतिविततस्य अस्य ब्रह्माण्डस्य महामते कः कर्ता परमः प्रोक्तः तन्मे ब्रूहि विधानतः कस्मात् एतत् समुत्पन्नं ब्रह्माण्डं मुनिसत्तम अनित्यं वा तथा नित्यं तद् अचक्ष्व द्विजोत्तम एककर्तृकम् एतद्वा बहुकर्तृकम् अन्यथा अकर्तृकं न कार्यं स्यात् विरोधो अयं विभाति मे इति सन्देहसन्दोहे मग्नं मां तारय अधुना विकल्पकोटिः कुर्वाणं संसारे अस्मिन् प्रविस्तरे ब्रुवन्ति शङ्करं केचित् मत्वा कारणं सदाशिवं महादेवं प्रलय उत्पत्तिवर्जितम् आत्मारामं सुरेशं च त्रिगुणं निर्मलं हरं संसारतारकं नित्यं सृष्टिस्थिति अन्तकारणम् अन्ये विष्णुं स्तुवन्ति येन सर्वेषां प्रभुम् ईश्वरं परमात्मानम् अव्यक्तं सर्वशक्तिसमन्वितं मुक्तिदं मुक्तिदं शान्तं सर्व आदिं सर्वतोमुखं व्यापकं शरणम् अनादिनिधनं हरिं दातारं च तथा च अन्ये ब्रुवन्ति सृष्टिकारणं तमे सर्ववेत्तारं सर्वभूतप्रवर्तकं चतुर्मुखं सुरेशानं नाभिपद्मभवं विभुं स्रष्टारं सर्वलोकानां सत्यलोकनिवासिनं दिनेशं प्रवदन्ति अन्ये सर्वेषं वेदवादिनः स्तुवन्ति चैव गायन्ति सायं प्रातर् अतन्द्रिताः यजन्ति च तथा यज्ञे वासवं च शतक्रतुं सहस्राक्षं देवदेवं सर्वेषां प्रभुम् उल्बणं यज्ञ अधीशं सुराधीशं त्रिलोकेशं शचीपतिं यज्ञानां चैव भोक्तारं सोमपप्रियं
वरुणं च तथा सोमं पावकं पवनं तथा यमं कुबेरं धनदं गणाधीशं तथा अपरे हैरम्बं गजवक्त्रं च सर्वकार्यप्रसादकं स्मरणात् सिद्धिदं कामं कामगं परं भवानीं केचन आचार्याः प्रवदन्ति अखिल अर्थदाम् आदिमायां महाशक्तिं प्रकृतिं पुरुष अनुगां ब्रह्मा एकता समापन्नां सृष्टिस्थिति अंतकारिणी ब्रह्मैकता समापन्नां सृष्टिस्थिति अंतकारिणीं मातरं सर्वभूतानां देवतानां तथैव च अनादिनिधनं पूर्णां व्यापिकां सर्वजन्तुषु ईश्वरीं सर्वलोकानां निर्गुणां सगुणां शिवां वैष्णवीं शाङ्करीं ब्राह्मीं वासवीं वारुणीं तथा वाराहीं नारसिंहीं च महालक्ष्मीं तथा अद्भुतां वेदमातरम् एकां च विद्यां भवतरोः स्थिरां सर्वदुःखनिहन्त्रीं स्मरणात् सर्वकामदां मोक्षदां च मुमुक्षूणां कामदां च फलार्थिनां त्रिगुण अतीतरूपां च गुणविस्तारकारकां निर्गुणां सगुणां तस्मात् तां ध्यायन्ति फल अर्थिनः निरञ्जनं निराकारं निर्लेपं निर्गुणं किल अरूपं व्यापकं ब्रह्म प्रवदन्ति मुनीश्वराः वेद उपनिषदि प्रोक्तः तेजोमय इति क्वचित् सहस्रशीर्षः पुरुषः सहस्रनयनः तथा सहस्रकरकर्णश्च सहस्र आस्यः सहस्रपात् विष्णोः पादम् अथ आकाशं परमं सम् उदाहृतं विरजं शान्तं प्रवदन्ति मनीषिणः पुरुषोत्तमं तथा च अन्ये प्रवदन्ति पुराविदः न एकः अपि इति वदन्ति अन्ये प्रभुः ईशः कदाचन अनीशवरम् अनीश्वरम् इदं सर्वं ब्रह्माण्डम् इति केचन न कदापि ईशजन्यं यज्जगत् एतत् अचिन्तितं सदा एव इदम् अनीशं च स्वभाव उत्थं सदा ईदृशम् अकर्ता असौ पुमान् प्रोक्तः प्रकृतिस्थो तथा च सा एवं वदन्ति सांख्याश्च मुनयः कपिलादयः एते सन्देहसन्दोहाः प्रभवन्ति तथा अपरे विकल्प उपहतं चेतः किं करोमि मुनीश्वर धर्म अधर्म विवक्षायां न मनो मे स्थिरं भवेत् को धर्मः कीदृशः अधर्मः चिह्नं नैव उपलभ्यते देवाः सद्गुण उत्पन्नाः सत्यधर्मव्यवस्थिताः पीड्यन्ते दानवैः पापैः कुत्र धर्मव्यवस्थितिः धर्मस्थिताः सदाचाराः पाण्डवा मम वंशजाः दुःखं बहुविधं प्राप्ताः तत्र धर्मस्य का स्थितिः अथो मे हृदयं तात वेपते अतीव संशये कुरु मे संशयं चेतः समर्थो असि महामुने त्राहि संसारवार्देः त्वं ज्ञानपोतेन मामुने मज्जन्तं च उत्पतन्तं च मग्नं मोहजल आविले इति श्रीमद् भागवते महापुराणे अष्टादशसहस्रां संहितायां तृतीयस्कन्धे भुवनेश्वरी वर्णनं नाम प्रथमोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ द्वितीयोऽध्यायः। यत्त्वया च महाबाहो पृष्टो अहं कुरु सत्तम तान् प्रश्नान् नारदः प्राह मया पृष्टः मुनीश्वरः। नारद उवाच व्यास किं ते ब्रवीमि अद्य पुरा अयं संशयो मम उत्पन्नः हृदये अत्यर्थं सन्देह आसारपीडितः गत्वा अहं पितरं स्थाने ब्रह्माणम् अमितओजसम् अपृच्छं यत्त्वया पृष्टं व्यास अद्य प्रश्नम् उत्तमं पितः कुतः समुत्पन्नं ब्रह्माण्डम् अखिलं विभो भवत्कृतेन वा सम्यक् किं वा विष्णुकृतं तु इदं रुद्रकृतं वा विश्वात्मन् ब्रूहि सत्यं जगत्पते आराधनीयः कः कामं सर्वोत्कृष्टश्च कः प्रभुः तत्सर्वं वद मे ब्रह्मन् सन्देहान् छिन्दी च अनग निमग्नः हि अस्मि संसारे दुःखरूपे अनृतोपमे सन्देह आन्दोलितं चेतः न प्रशाम्यति कुत्रचित् न तीर्थेषु न देवेषु साधनेषु इतरेषु च अविज्ञाय परं तत्त्वं कुतः शान्तिः परन्तप विकीर्णं बहुधा चित्तं न एकत्र स्थिरतां व्रजेत् किं स्मरामि जेकं वा
कं व्रजामि अर्चयामि कं स्तौमि कं न अभिजानामि देवं सर्वेश्वरेश्वरं ततो मां प्रत्युवाच इदं ब्रह्मा लोकपितामहः मया सत्यवती सूनो कृते प्रश्ने सुदुस्तरे ब्रह्म उवाच किं ब्रवीमि सुत अद्य अहं दुर्बोधं प्रश्नमुत्तमं त्वया अशक्यं महाभाग विष्णोः अपि सुनिश्चयात् रागी कोऽपि न जानाति संसारे अस्मिन् महामते विरक्तश्च विजानाति निरीहः यो विमत्सरः एकार्णवे पुरा जाते नष्टे स्थावरजङ्गमे भूतमात्रे समुत्पन्ने संजज्ञे कमलात् अहं न अपश्यं तरणिं सोमं न वृक्षान् न च पर्वतान् कर्णिकायां समाविष्टः चिन्ताम् अकरवं तदा कस्मादहं समुद्भूतः सलिले अस्मिन् महार्णवे को मे त्राता प्रभुः कर्ता संहर्ता वा युग अत्यये न च भूः विद्यते स्पष्टा यद् आधारं जलं तु इदं पङ्कजं कथम् उत्पन्नं प्रसिद्धं रूढियोगयोः पश्यामि अद्य अस्य पङ्कं तं मूलं वै पङ्कजस्य च भविष्यति धरा तत्र मूलं नास्ति अत्र संशयः सलिले तत्र यावद् वर्षसहस्रकम् अन्वेषमाणः धरणीं न अवाप तां यदा तदा तपस्तप इति च आकाशे वाग् अभूत् अशरीरिणी ततो मया तपस्तप्तं पद्मे वर्षसहस्रकं सृज इति पुनरुद्भूता वाणी तत्र श्रुता मया विमूढो अहं तद् आकर्ण्य कं सृजामि करोमि किं तदा दैत्यौ अपि प्राप्तौ दारुणौ मधुकैडभौ ताभ्यां विभीषितश्च अहं युद्धाय मकरालये ततो अहं नाळम् आलम्ब्य वारिमध्यम् अवातरम् तदा तत्र मया दृष्टः पुरुषः परम अद्भुतः मेघश्यामशरीरस्तु पीतवासाः चतुर्भुजः शेषशायी जगन्नाथः वनमाला विभूषितः शङ्खचक्र गदा पद्माद्या आयुधैः सुविराजितः तम् अद्राक्षं महाविष्णुं शेषपर्यङ्कशायिनं योगनिद्रासमाक्रान्तम् अविस्पन्दिनम् अच्युतं शयानं तं समालोक्य भोगिभोग उपरि स्थितं चिन्ता मम अद्भुता जाता किं करोमि नारद मया स्मृता तदा देवी स्तुता निद्रास्वरूपिणी देहात् निर्गत्य सा देवी गगने संस्थिता शिवा आवितर्क्य शरीरा सा दिव्याभरणमण्डिता विष्णोः देहं विहाय आशु विरराज नभस्थिता उदतिष्ठतमेयात्मा तया मुक्तः जनार्दनः पञ्चवर्षसहस्राणि कृतवान् युद्धम् उत्तमं तदा विलोकितौ दैत्यौ हरिणा विनिपातितौ उत्सङ्गं विपुलं कृत्वा तत्र एव निहतौ च तौ रुद्रः तत्रैव सम्प्राप्तः यत्र आवां संस्थितौ उभौ त्रिभिः संवीक्षित अस्माभिः स्वस्था देवी मनोहरा संस्तुता परमाशक्तिः वाचा अस्मान् अवस्थितान् संस्तुता परमाशक्तिः उवाच अस्मान् अवस्थितान् कृपावलोकनैः कृत्वा पावनैः मुदितान् अथ देवी उवाच क अज ईशाः स्वानि कार्याणि कुरुध्वं सम् अतन्द्रिताः सृष्टिस्थितिविशिष्टानि हतौ एतौ महासुरौ कृत्वा स्वानि निकेतानि वसध्वं विगतज्वराः प्रजाः चतुर्विधाः सर्वाः सृजध्वं स्वविभूतिभिः ब्रह्मोवाच तच्छ्रुत्वा वचनं तस्याः पेशलं सुखदं मृदु अब्रूमताम् अशक्ताः स्मः कथं कुर्मः तु इमाः प्रजाः न मही वितता मातः सर्वत्रं विततं जलं न भूतानि गुणाः चापि तन्मात्राणि इन्द्रियाणि च तद आकर्ण्य वचो अस्माकं शिवा जाता स्मित आनना झटिति एव आगतां तत्र विमानं गगनाशुभं सा उवाच अस्मिन् सुराः कामं विषद्वं गतसाध्वसाः विमाने ब्रह्म विष्णु ईशाः दर्शयामि अद्य च अद्भुतं
तन्निशम्य वचस्तस्याः ओमिति उक्त्वा पुनर्वयं समारुह्य उपविष्टाः स्मः। विमाने रत्नमण्डिते मुक्तादामसु संवीते किङ्किणीजालशब्दिते सुरसन्निभे रम्ये त्रयः तत्र अविशङ्किताः। सा उपविष्टान् ततः दृष्ट्वा देवी अस्मान् विजितेन्द्रियान् स्वशक्त्या तद्विमानं वै नोदयामास च अम्बरे। इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां तृतीयस्कन्धे विमानेन ब्रह्मादीनां गतिवर्णनं नाम द्वितीयोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। दशमोऽध्यायः। इत्युक्त्वा विरते विष्णौ देवदेवे जनार्दने उवाच शङ्करः शर्वः प्रणतः पुरतस्थितः। शिव उवाच यदि हरिः तव देवी विभावजः तदनुपद्मज एव तव उद्भवः। किम् अहम् अत्र तवापि न सद्गुणः सकललोकविदौ चतुरा शिवे। त्वमसि भूः सलिलं पवनः तथा कमपि वह्निगुणश्च तथा पुनः जननी तानि पुनः करणानि च त्वमसि बुद्धिमनो अपि अथ हुङ्कृतिः न च वदन्ति च ये अन्यथा हरिहर अजकृतं निखिलं जगत्। तव कृताः त्रयः एव सदैव ते विरचयन्ति जगत् सचराचरम्। अवनिवायुखे वह्निजलादिभिः स विषयैः सगुणैश्च जगद्भवेत् यदि तदा कथम् अद्य च तत्स्फुटं प्रभवति इति तव अम्ब कलामृते भवसि सर्वमिदं सचराचरं। त्वम् अज विष्णु शिव आकृति कल्पितं विविधवेषविलासकुतूहलैः विरमसे रमसे अम्ब यथारुचि। सकललोकसिच्युः अहं हरिः कमलभूश्च भवाम यदा अम्बिके तव पादाम्बुजपांसु परिग्रहं सम् अधिगम्य तदा ननु चक्रिम। यदि दयार्द्रमना न तत् सदा अम्बिके कथम् अहं विहितश्च तमो गुणः कमलजश्च रजोगुणसम्भवः सुविहितः किम् उ सत्त्वगुणो हरिः। यदि न ते विषमामतिः अम्बिके कथम् इदं बहुधा विहितं जगत्। सचिव भूपति भृत्य जनावृतं बहुधनैः अदनैश्च समाकुलं तव गुणाः त्रय एव सदा क्षमाः प्रकटन अवनसंहरणेषु वै हरिहरद्रुहिणाश्च क्रमात् त्वया विरचिताः त्रिजगतां किल कारणं परिचितानि मया हरिणा तथा कमलजेन विमानगतेन वै पतिगतैः भुवनानि कृतानि वा कथय केन भवानि नवानि च। सृजसि पासि जगदम्बिके स्वकलया कियदिच्छति नाशितुम् रमयसे स्वपतिं पुरुषं सदा तव गतिं न हि विद्म वयं शिवे। जननि देहि पदाम्बुजसेवनं युवति भावगतानि नः सदा पुरुषतामधिगम्य पदाम्बुजात् विरहिताः क्व लभेम सुखं स्फुटं न रुचिः अस्ति मम अम्ब पदाम्बुजं तव विहाय शिवे भुवनेषु अलं निवसितुं नरदेहमवाप्य च त्रिभुवनस्य पति त्वम् अवाप्य वै। सुदती नास्ति मनागपि मे रतिः युवति भावमवाप्य तव अन्तिके पुरुषता क्व सुखाय भवति अलं तव पदं न यद् ईक्षणगोचरं त्रिभुवनेषु भवतु इयम् अम्बिके मम सदैव हि कीर्तिः अनाविला। युवति भावमवाप्य पदाम्बुजं परिचितं तव संसृतिनाशनम् भुवि विहाय तव अन्तिकसेवनं कः इह वाञ्छति राज्यमकण्टकं त्रुटिः असौ किल याति युगात्मता न निकटं यदि ते अङ्घ्रिसरोरुहं तपसि ये निरताः मुनयः अमलाः तव विहाय पदाम्बुजपूजनं जननी ते विधिना किल वञ्चिताः परिभवः विभवे परिकल्पितः न तपसा न दमेन समाधिना न च तथा विहितैः क्रतुभिः यथा तव पदाब्जपरागनिषेवणात् भवति मुक्तिः अजे भवसागरात्। कुरुदयां दयसे यदि देवि मां कथय मन्त्रम् अनाविलम् अद्भुतं समभवं
प्रजपन् सुखितः हि अहं सुविशदं च नवार्णम् अनुत्तमं प्रथमजन्मनि च अधिगतः मया तदधुना न विभाति नवाक्षरः कथय माम् अनुम् अद्य भवार्णवात् जननी तारय तारय तारके ब्रह्मोवाच इत्युक्ता सा तदा देवी शिवेन अद्भुततेजसा उच्चचार अम्बिका मन्त्रं प्रस्फुटं च नवाक्षरं तं गृहीत्वा महादेवः परामुदमवापः प्रणम्य चरणौ देव्याः तत्र एव अवस्थितः शिवः जपन् नवाक्षरं मन्त्रं कामदं मोक्षदं तदा बीजयुक्तं शुभ उच्चारं शङ्करः तस्तिवान् तदा तं तथा अवस्थितं दृष्ट्वा शङ्करं लोकशङ्करम् उवाच अवोचं तां महामाया संस्थितः अहं पदान्तिके न वेदाः त्वाम् एवं कलयितुम् इह आसन्न पटवः यतः ते न ऊचुः त्वां सकलजनदात्रीम् अविकलां यदा स्वाहा भूता सकलमखहोमेषु विहिता तदा त्वं सर्वज्ञा जननी खलु जाता त्रिभुवने कर्ता अहं प्रकरोमि सर्वमखिलं ब्रह्माण्डम् अत्यद्भुतं को अन्यः अस्ति इह चराचरे त्रिभुवने मत्तः समर्थः पुमान् धन्यो अस्मि अत्र न संशयः किल यदा ब्रह्मास्मि लोक अतिगः मग्नो अहं भवसागरे परिवर्तते गर्व अभिवेशात् इति अद्याहं तव पादपङ्कजपरागाध आधानगर्वेण वै धन्योऽस्मि इति यथार्थवादनिपुणः जातः प्रसादाच्च ते याचे त्वां भवभीतिनाशचतुरा मुक्तिप्रदं च ईश्वरीं हित्वा मोहकृतं महा आर्तिनिगडं त्वद्भक्तियुक्तं कुरु अतो अहं च जातः विमुक्तः कथं स्यां सरोजात् अमेयात् तदा आविष्कृतात् वै सरोजात् अमेयात् त्वद् आविष्कृतात् वै तव आज्ञाकरः किङ्करो अस्मि इति नूनं शिवे पाहि मां मोहमग्नं भवाब्धौ न जानन्ति ये मानवाः ते वदन्ति प्रभुं मां तव आद्यं चरित्रं पवित्रं यजन्ति इह ये याजकाः स्वर्गकामाः न ते प्रभावं विदन्ति इह कामं त्वया निर्मितो अहं विदित्वे विहारं विकर्तुं चतुर्धा विदाय आदिसर्गम् अहं वेद्मिको अन्यः विवेद आदिमाये क्षमस्व अपराधं तु अहङ्कारजं मे क्षमं ये अष्टदा योगमार्गे प्रवृत्ताः प्रकुर्वन्ति मूढाः समाधौ स्थिता वै न जानन्ति ते नाम मोक्षप्रदं वा सम् उच्चारितं जातु मातः मिषेण विचारे परे तत्त्वसङ्ख्याविधाने पदे मोहिताः नाम ते संविहाय न किं ते विमूढाः भवाब्धौ भवानी त्वमेव असि संसारमुक्तिप्रदा वै परं तत्त्वविज्ञानमाद्यैः जनैः यैः अजे च अनुभूतं त्यजन्ति एव ते किम् दिमेश अर्धमात्रं पवित्रं चरित्रं शिवा च अम्बिका शक्तिः ईशा इति नाम न किं त्वं समर्थासि विश्वं विधातुं दृशा एव आशु सर्वं चतुर्धा विभक्तं विनोदार्थमेवं विधिं मां विधाय आदिसर्गे किल इदं करोषि इति कामं हरिः पालकः किं त्वया असौ मदोः वा तथा कैटभात् रक्षितः सिन्धुमध्ये हरः संहृतः किं त्वया असौ न काले कथं मे भ्रुवोः मध्यदेशात् स जातः न ते जन्म कुत्रापि दृष्टं श्रुतं वा कुतः सम्भवः तेन कोऽपि इह वेद किल आद्या असि शक्तिः त्वमेका भवानी स्वतन्त्रैः समस्तैः अतो बोधितासि त्वया संयुतो अहं विकर्तुं समर्थः हरिः त्रातुम् अम्ब त्वया संयुतश्च हरः सम्प्रकर्तुं त्वया एव इह युक्तः क्षमान अद्य सर्वे त्वया विप्रयुक्ताः यथाहं हरिः शङ्करः किं तथा अन्ये न जाता न सन्ति इह न वा अभविष्यन् न मुह्यन्ति के अस्मिन् तव अत्यन्तचित्रे विनोदे विवाद आस्पदे
अल्प आशयानाम् अकर्ता गुणस्फुट एव अद्य देवः निरीहः अनुपादिः सदैव अकलश्च तथापि ईश्वरः ते वितीर्णं विनोदं सुसम्पश्यति इति आहुः एवं विधिज्ञाः दृष्टादृष्टविभेदे अस्मिन् प्राक्त्वत्तः वै पुमान् परः न अन्यः कोऽपि तृतीयः अस्ति प्रमेयेषु विचारिते न मिथ्यादेव वाक्यं वै कल्पनीयं कदाचन विरोधो अयं मया अत्यन्तं हृदये तु विशङ्कितः एवमेव अद्वितीयं यद्ब्रह्मवेदा वदन्ति वै साख्यं त्वं वापि असौ वाक्यं सन्देहं विनिवर्तय निस्संशयं न मे चेतः प्रभवति अविशङ्कितं द्वित्वा एकत्वविचारे अस्मिन् निमग्नं क्षुल्लकं मनः स्वमुखेन अपि सन्देहं चेतुमर्हसि मामकं पुण्ययोगाच्च मे प्राप्ता सङ्गतिः तव पादयोः पुमानसि त्वं स्त्री वा असि वद विस्तरतो मम ज्ञात्वा अहं परमां शक्तिं मुक्तः स्यां भवसागरात् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां तृतीयस्कन्धे हरब्रह्मकृतस्तुतिवर्णनं नाम पञ्चमोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ षष्ठोऽध्यायः। ब्रह्म उवाच इति पृष्टा मया देवी विनय अवनतेन च उवाच वचनं श्लक्ष्मम् आद्या भगवती सा देवी उवाच सदा एकत्वं न भेदो अस्ति सर्वदा एव मम अस्य च यः असौ सा अहं यः असौ भेदो अस्ति मति विभ्रमात् आवयोः अन्तरं सूक्ष्मं यो वेद मतिमान् हि सः विमुक्तः स तु संसारात् मुच्यते न अत्र संशयः। एकमेव अद्वितीयं वै ब्रह्म नित्यं सनातनं द्वैतभावं पुनर्याति काले उत्पत्तिसंज्ञके यथा द्वीपः तथा उपादेः योगात् सञ्जायते द्विधा छाया इव आदर्शमध्ये वा प्रतिबिम्बं तथा आवयोः भेद उत्पत्तिकाले वै सर्गार्थं प्रभवति अज दृश्य अदृश्य विभेदो अयं द्वैविध्ये सति सर्वथा न अहं स्त्री न पुमांश्च अहं न क्लीबं सर्गसंक्षये सर्गे सति विभेदः स्यात् कल्पितः अयं धिया पुनः अहं बुद्धिः अहं श्रीः च धृति कीर्ति स्मृतिः तथा श्रद्धा मेधा दया लज्जा क्षुधा तृष्णा तथा क्षमा कान्तिः क्षान्तिः पिपासा च निद्रा तन्द्रा जरा अजरा विद्या अविद्या स्पृहा वाञ्छा शक्तिश्च अशक्तिरेव च वसा मज्जा च त्वक् च अहं दृष्टिः वाक् नृत अनृता परा मध्या च पश्यन्ति नाड्यः अहं विविधाश्च याः किं न अहं पश्य संसारे मद्वियुक्तं किम् अस्ति सर्वमेव अहम् इत्येवं निश्चयं विद्धि पद्मज एतैः मे निश्चितैः रूपैः विहीनं किं वदस्व मे तस्मात् अहं विदे च अस्मिन् सर्गे वै वितत अभवं नूनं सर्वेषु देवेषु नाना नामधरा हि अहं भवामि शक्तिरूपेण करोमि च पराक्रमं गौरी ब्राह्मी तथा रौद्री वाराही वैष्णवी शिवा वारुणी च अथ गौबेरी नारसिंही च वासवी उत्पन्नेषु समस्तेषु कार्येषु प्रविशामि तान् करोमि सर्वकार्याणि निमित्तं तं विदाय वै जले शीतं तदा वह्नौ वा ओष्ण्यं ज्योतिः दिवाकरे निशानाते हिमा कामं प्रभवामि यथा तथा मया त्यक्तं विधेनूनं स्पन्दितुं न क्षमं भवेत् जीवजातं च संसारे निश्चयः अयं ब्रुवे त्वयि अशक्तः शङ्करः हन्तुं दैत्यान् किल मया उज्जितः शक्तिहीनं नरं ब्रूते लोकश्चैव अतिदुर्बलं रुद्रहीनं विष्णुहीनं न वदन्ति जनाः किल शक्तिहीनं यथा सर्वे प्रवदन्ति नराधमं पतितः स्खलितः भीतः शान्तः शत्रुवशं गतः अशक्तः प्रोच्यते लोके न अरुद्रः कोऽपि कथ्यते तद्विद्धि कारणं शक्तिः यदा त्वं च सृच्छसि भविता च यदा युक्तः शक्त्या कर्ता तदा अखिलं तथा हरिः तथा शम्भुः तथा इन्द्रः अथ विभावसुः शशि सूर्यो यमः त्वष्टा वरुणः पवनः तथा धरा स्थिरा तदा धर्तुं शक्तियुक्ता यदा भवेत् अन्यथा च चेत् अशक्ता स्यात्
परमाणोश्च धारणे तथा शेषः तथा कूर्मः ये अन्ये सर्वे च दिग्गजाः मद्युक्ता वै समर्थाश्च स्वानि कार्याणि साधितुं जलं पिबामि सकलं संहरामि विभावसुं पवनं स्तम्भयामि अद्य यदिच्छामि यथा अचरं तत्त्वानां चैव सर्वेषां कदापि कमल उद्भव असतां भावसन्देहः कर्तव्यः न कदाचित् प्राग् अभावः स्यात् प्रध्वंस अभाव एव वा मृत्पिण्डेषु कपालेषु घट अभावः यथा तथा अद्य पृथ्वी नास्ति क्व गता इति विचारणे सञ्जाता इति विज्ञेया अस्याः हातो परमाणवः शाश्वतं क्षणिकं शून्यं नित्य अनित्यं सकर्तृकम् अहङ्कार अग्रिमञ्चैव सप्तभेदैः विवक्षितं गृहाण अज महत्तत्त्वम् अहङ्कारः तद् उद्भवः ततः सर्वाणि भूतानि रचयस्व यथा पुरा व्रजन्तु स्वानि दिष्ण्यानि विरच्य निवसन्तु वः स्वानि च कार्याणि कुर्वन्तु दैवभाविताः गृहाण इमां विदेशक्तिं सुरूपां चारुहासिनीं महासरस्वतीं नाम्ना रजोगुणयुतां वरां श्वेताम्बरधरां दिव्यभूषणभूषितां वरासनसमारूढां क्रीडार्थं सहचारिणीं एषा सहचरी नित्यं भविष्यति वराङ्गना मा अवमुंस्था विभूतिं मे मत्वा पूज्यतमां प्रियां गच्छ त्वम् आनय सार्धं सत्यलोकं बत आशु वै बीजात् चतुर्विधं सर्वं समुत्पादय साम्प्रतं लिङ्गकोशाश्च जीवैः तैः सहिताः कर्मभिः तथा वर्तन्ते संस्थिताः काले तान् कुरु त्वं यथा पुरा काल कर्म स्वभाव आख्यैः कारणैः सकलं जगत् स्वभाव स्वगुणैः युक्तं पूर्ववत् स चराचरं माननीयः त्वया विष्णुः पूजनीयश्च सर्वदा सत्त्वगुणप्रधानत्वात् अधिकः सर्वतः सदा यदा हि कार्यं वः भविष्यति दुरत्ययं करिष्यति पृथिव्यां वै अवतारं तदा हरिः तिर्यग्योनौ अथ अन्यत्र मानुषीं तनुमाश्रितः दानवानां विनाशं वै करिष्यति जनार्दनः भवो अयं ते सहायश्च भविष्यति महाबलः समुत्पाद्य सुरान् सर्वान् विहरस्व यथा सुखं ब्राह्मणाः क्षत्रिया वैश्याः नानायज्ञैः स दक्षिणैः यजिष्यन्ति विधानेन सर्वान् वः सुसमाहिताः मन्नाम उच्चारणात् सर्वे मखेषु सकलेषु च सदा तृप्ताश्च सन्तुष्टाः भविष्यद्वं सुराः किल शिवश्च माननीयः वै सर्वथा यत् तमोगुणः यज्ञकार्येषु सर्वेषु पूजनीयः प्रयत्नतः यदा पुनः सुराणां वै भयं दैत्यात् भविष्यति शक्तयः मे तदा उत्पन्नाः हरिष्यन्ति सुविग्रहाः वाराही वैष्णवी गौरी नारसिंही सदाशिवा एताः च अन्याश्च कार्याणि कुरु त्वं कमलोद्भव नवाक्षरम् इमं मन्त्रं बीजध्यानयुतं सदा मन्त्राणाम् उत्तमो अयं वै त्वं जानीहि महामते हृदये ते सदा धार्यः सर्वकामार्थसिद्धये इत्युक्त्वा मां जगन्माता हरिं प्राह शुचिस्मिता विष्णो व्रज गृहाण इमां महालक्ष्मी मनोहरां सदा वक्षस्थले स्थाने भविता न अत्र संशयः क्रीडार्थं ते मया दत्ता शक्तिः सर्वार्थदा शिवा त्वया इयं न अवमन्तव्या माननीया च सर्वदा लक्ष्मीनारायण आख्यः अयं योगः वै विहितो मया जीवनार्थं कृता यज्ञा देवानां सर्वथा मया अविरोधेन संगेन वर्तितव्यं त्रिभिः सदा त्वं च वेदाः शिवस्तु एते देवाः मद्गणसम्भवाः मान्याः पूज्याश्च सर्वेषां भविष्यन्ति न संशयः ये विभेदं करिष्यन्ति मानवाः मूढचेतसः निरयं ते गमिष्यन्ति विभेदात् न अत्र संशयः
यो हरिः स शिवः साक्षात् यः शिवः स स्वयं हरिः एतयोः भेदम् आतिष्ठन् नरकाय भवेत् नरः तथैव द्रुहिणः ज्ञेयः न अत्र कार्याविचारणा अपरः गुणभेदो अस्ति शृणु विष्णो ब्रवीमि ते मुख्यः सत्त्वगुणः ते अस्तु परमात्म विचिन्तने गौणत्वे अपि परौ ख्यातौ रजोगुण तमोगुणौ लक्ष्म्या सह विकारेषु नानाभेदेषु सर्वदा रजोगुणयुतः भूत्वा विहरस्व अनया सह वाग्बीजं कामराजं च मायाबीजं तृतीयकं मन्त्रो अयं त्वं रमाकान्त मद्दत्तः परम अर्थदः गृहीत्वा जप तं नित्यं विहरस्व यथा सुखं न ते मृत्युभयं विष्णु न कालप्रभवं भयं यावद् एष विहारः मे भविष्यति सुनिश्चयः संहरिष्यामि अहं सर्वं यदा विश्वं चराचरं भवन्तः अपि तदा नूनं मयि लीना भविष्यत स्मर्तव्यो अयं सदा मन्त्रः कामदः मोक्षदः तथा उद्गीतेन च संयुक्तः कर्तव्यः शुभम् इच्छता कारयित्वा अथ वैकुण्ठं वस्तव्यं पुरुषोत्तम विहरस्व यथा कामं चिन्तयन् मां सनातनीं ब्रह्मोवाच इत्युक्त्वा वासुदेवं सा त्रिगुणा प्रकृतिः परा निर्गुणा शङ्करं देवम् अवोचत् अमृतं वचः देवी उवाच गृहाण हर गौरीं त्वं महाकालीं मनोहरां कैलासं कारयित्वा च विहरस्व यथा सुखं मुख्याः तमोगुणः ते अस्तु गौणः सत्त्वरजोगुणौ विहर असुरनाशार्थं रजोगुण तमोगुणौ तपस्तप्तं यथा कर्तुं स्मरणं परमात्मनः सर्वसत्त्वगुणः शान्तः गृहीतव्यः सदा अनग सर्वथा त्रिगुणा यूयं सृष्टिस्थिति अंतकारकाः येभिः विहीनं संसारे वस्तु न एव अत्र कुत्रचित् वस्तुमात्रं तु यद् दृश्यं संसारे त्रिगुणं हि तत् दृश्यं च निर्गुणं लोके न भूतं न भविष्यति निर्गुणः परमात्मा असौ न तु दृश्यः कदाचन सगुणा निर्गुणा च अहं समये शङ्करोत्तमा सदा अहं कारणं शम्भो न च कार्यं कदाचन सगुणा कारणत्वात् वै निर्गुणा पुरुष अन्तिके महत्तत्त्वम् अहङ्कारः गुणाः शब्दादयः तदा कार्यकारणरूपेण संसरन्ते तु अहर्निशं सद् उद्भूतः तु अहङ्कारः तेन अहं कारणं शिवा अहङ्कारश्च मे कार्यं त्रिगुणः असौ प्रतिष्ठितः अहङ्कारात् महत्तत्त्वं बुद्धिः सा परिकीर्तिता महत्तत्त्वं हि कार्यं स्यात् अहङ्कारः हि कारणं तन्मात्राणि तु अहङ्कारात् उत्पद्यन्ते सदैव हि कारणं पंचभूतानां तानि सर्वसमुद्भवे कर्मेन्द्रियाणि पंच एव पंचज्ञानेन्द्रियाणि च महाभूतानि पंच एव मनः षोडशमेव च कार्यं च कारणं चैव गुणो अयं षोडशात्मकः परमात्मा पुमान् आद्यः न कार्यं न च कारणम् एवं सदुद्भवः शम्भो सर्वेषाम् आदिसम्भवे संक्षेपेण मया प्रोक्तः तव तत्र समुद्भवः व्रजन्तु अद्य विमानेन कार्यार्थं मम सत्तमाः स्मरणादर्शनं तुभ्यं दास्ये अहं विषमे स्थिते स्मर्तव्या अहं सदा देवाः परमात्मा सनातनः उभयोः स्मरणादेव कार्यसिद्धिः असंशयम् ब्रह्मोवाच इत्युक्त्वा विससर्ज अस्मान् दत्त्वा शक्तिः सुसंस्कृताः विष्णवे अथ महालक्ष्मीं अहाकाळीं शिवाय च महासरस्वतीं मह्यं स्थानात् तस्मात् विसर्जिताः स्थलान्तरं समासाद्य ते जाताः पुरुषा वयं चिन्तयन्तः स्वरूपं तत्प्रभावं परम अद्भुतं विमानं तत् समासाद्य सम्रूढाः तत्र वै त्रयः न द्वीपः असौ न सा देवी सुधा सिन्धुः तथैव च पुनर्दृष्टं विमानं वै तत्र अस्माभिः न च अन्यथा आसाद्य तस्मिन् वितते विमाने प्राप्ताः वयं पङ्कजसन्निधौ च
महार्णवे यत्र हतौ दुरत्ययौ मुरारिनाथौ मधुकैडवाक्यौ इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्र्यां संहितायां तृतीयस्कन्धे ब्रह्मणे श्रीदेव्या उपदेशवर्णनं नाम षष्ठोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ सप्तमोऽध्यायः। ब्रह्मोवाच एवं प्रभावा सा देवी मया दृष्टा अथ विष्णुना शिवेन अपि महाभाग तास्ताः देव्यः पृथक् पृथक्। व्यास उवाच इति आकर्ण्य पितुर्वाक्यं नारदः मुनिसत्तमः पप्रच्छ परमप्रीतः प्रजापतिम् इदं वचः। नारद उवाच पुमान् आद्यः विनाशी यः निर्गुणः अच्युतिः अव्ययः दृष्टः चैव अनुभूतश्च तद्वदस्व पितामहः। त्रिगुणा वीक्षिता शक्तिः निर्गुणा कीदृशी पितः तस्याः स्वरूपं मे ब्रूहि। पुरुषस्य च पद्मज यदर्थं च मया तप्तं श्वेतद्वीपे महातपः दृष्टाः सिद्धा महात्मानः तापसाः गतमन्यवः। परमात्मा न सम्प्राप्तः मया असौ दृष्टिगोचरः। पुनः पुनः तपस्तीव्रं कृतं तत्र प्रजापते भवता सगुणा शक्तिः दृष्टा ताता मनोरमा निर्गुणा निर्गुणश्चैव कीदृशौ तौ वदस्व मे। व्यास उवाच इति पृष्ठः पिता तेन नारदेन। प्रजापतिः उवाच वचनं तथ्यं स्मितपूर्वं पितामहः। ब्रह्मोवाच निर्गुणस्य मुने रूपं न भवेत् दृष्टिगोचरं दृश्यं च नश्वरं यस्मात् अरूपं दृश्यते कथं। निर्गुणा दुर्गमा शक्तिः निर्गुणश्च तथा पुमान् ज्ञानगम्यं मुनीनां तु भावनीयौ तथा पुनः अनादिनिधनौ विद्धि सदा प्रकृतिपूरुषौ विश्वासेन अभिगम्यौ तौ न अविश्वासेन कर्हिचित्। चैतन्यं सर्वभूतेषु यत्तद् विद्धि परमात्मकं तेजः सर्वत्रगं नित्यं नानाभावेषु नारद तच्च तां च महाभाग व्यापकौ विद्धि सर्वगौ। ताभ्यां विहीनं संसारे न किञ्चित् वस्तु विद्यते। तौ विचिन्त्यौ सदा देहे मिश्रीभूतौ सदा अव्ययौ एकरूपौ चिदात्मानौ निर्गुणौ निर्मलौ उभौ। या शक्तिः परमात्मा असौ यो असौ सा परमामथा अन्तरं न एतयोः कोऽपि सूक्ष्मं वेद च नारद। अधीत्य सर्वशास्त्राणि वेदान् स अङ्गांश्च नारद न जानाति तयोः सूक्ष्मम् अन्तरं विरतिं विना। अहङ्कारकृतं सर्वं विश्वं स्थावरजङ्गमं कथं तद्रहितं पुत्र भवेत् कल्पशतैरपि। निर्गुणं सगुणः पुत्र कथं पश्यति चक्षुषा सगुणं च महाबुद्धे चेतसा संविचार्य। पित्तेन आच्छादिता जिह्वा चक्षुश्च मुनिसत्तम कटुपित्तं विजानाति रसं रूपं न तत्तथा। गुणैः समावृतं चेतः कथं जानाति निर्गुणम् अहङ्कार उद्भवं तच्च तद्विहीनं कथं भवेत्। यावत् न गुण विच्छेदः तावत् तद्दर्शनं कुतः तं पश्यति तदा चित्ते यदा अहङ्कारवर्जितः। नारद उवाच स्वरूपं देवदेवेश त्रयाणामेव विस्तरात् गुणानां यत् स्वरूपः अस्ति हि अहङ्कारः त्रिरूपकः सात्विकः राजसश्चैव तामसश्च तथा अपरः। विभेदेन स्वरूपाणि वद स्वपुरुषोत्तम यज्ञात्वा विप्रमुच्ये अहं ज्ञानं तद्वद मे प्रभो। गुणानां लक्षणानि एव विततानि विभागशः। ब्रह्मा उवाच त्रयाणां शक्तयः तिस्रः तद् ब्रवीमि तव अनघ। ज्ञानशक्तिः क्रियाशक्तिः अर्थशक्तिः तथा अपरा। सात्विकस्य ज्ञानशक्ति राजसस्य क्रियात्मिका द्रव्यशक्तिः तामसस्य तिस्रः च कथिताः तव। तेषां कार्याणि वक्ष्यामि शृणु नारद तत्त्वतः। तामस्याः द्रव्यशक्तेः च शब्दस्पर्शसमुद्भवः रूपं रसश्च गन्धश्च तन्मात्राणि प्रचक्षते। शब्द एकगुणम् आकाशं वायुः स्पर्शगुणस्तथा। सुरूप एकगुणः अग्निश्च जलं रसगुणात्मकं पृथ्वी गन्धगुणाज्ञेया सूक्ष्माणि एतानि नारद। दश एतानि मिलित्वा तु द्रव्यशक्तियुतानि वै। तामस अहङ्कारजगः स्यात् सर्गः तद् अनुवृत्तिकः। राजस्याश्च क्रियाशक्तेः उत्पन्नानि शृणुष्व मे। श्रोत्रं त्वक् रसना चक्षुः घ्राणं चैव च पंचमं ज्ञानेन्द्रियाणि च एतानि तथा कर्मेन्द्रियाणि च वाक्पाणिपादपायुश्च गुह्यान् तानि च पंच वै। प्राणः अपानश्च व्यानश्च समान उदान वायवः पंचदश मिलित्वा एव राजसः सर्ग उच्यते। साधनानि किल एतानि क्रियाशक्तिमयानि च उपादानं किल एतेषां चित् अनुवृत्तिः उच्यते। ज्ञानशक्तिसमायुक्ताः सात्विकाच्च समुद्भवाः दिशो वायुश्च सूर्यश्च वरुणश्च अश्विनौ अपि। ज्ञानेन्द्रियाणां पञ्चानां पञ्च अधिष्ठातृदेवताः
चन्द्रः ब्रह्मा तथा रुद्रः क्षेत्रज्ञश्च चतुर्थकः इत्यन्तः करणाख्यस्य बुद्धि आदेहे च अधिदैवतं चत्वारि एव तथा प्रोक्ताः किल अधिष्ठातृदेवताः मनसा सह च एतानि नूनं पञ्चदशैव तु सात्विकस्य तु सर्गो अयं सात्विकाख्यः प्रकीर्तितः स्थूलसूक्ष्मादिभेदेन द्वे रूपे परमात्मनः ज्ञानरूपं निराकारं निदानं तत् प्रचक्षते साधकस्य तु ध्यान आदौ स्थूलरूपं प्रचक्षते शरीरं सूक्ष्ममेव इदं पुरुषस्य प्रकीर्तितं मम चैव शरीरं वै सूत्रम् इति अभिधीयते स्थूलं शरीरमर्च्यामि ब्रह्मणः परमात्मनः शृणु नारद यत्तेन यश्रुत्वा विप्रमुच्यते तन्मात्राणि पुरा उक्तानि भूतसूक्ष्माणि यानि वै पञ्चीकृत्य तु तानि एव पञ्चभूतसमुद्भवः पञ्चीकरणभेदो अयं शृणु संवदतः किल प्रथमं रसतन्मात्राम् उपादाय मनसि अपि कल्पयेत् च तथा तद्वै यथा भवति च उदकं शिष्टानां चैव भूतानाम् अंशान् कृत्वा पृथक् पृथक् उदके मिश्रयेत् च अंशान् कृते रसमये ततः तदा भूतविभागे च चैतन्ये च प्रकाशिते चैतन्यस्य प्रवेशात् तदा अहम् इति संशयः प्रतीयमाने तेन एव विशेषेण अभिमानतः आदिनारायणः देवः भगवान् इति च उच्यते घनीभूते अथ भूतानां विभागे स्पष्टतां गते वृद्धिं प्राप्य गुणैः च इत्थम् एक गुणवृद्धितः आकाशस्य गुणश्च एकः शब्द एव न च अपरः शब्दस्पर्शौ च वायोश्च द्वौ गुणौ परिकीर्तितौ अग्नेः शब्दश्च स्पर्शश्च रूपम् एते त्रयो गुणाः शब्दस्पर्शरूपरसाः चत्वारः वै जलस्य च स्पर्शशब्दरसारूपं गन्धश्च पृथिवीगुणाः एवं मिलितयोः योगैश्च ब्रह्माण्ड उत्पत्तिः उच्यते सर्वे जीवाः मिलित्वा एव ब्रह्माण्डं समुद्भवाः चतुरशीतिलक्षश्च प्रोक्ता वै जीवजातयः इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां तृतीयस्कन्धे तत्त्वनिरूपणवर्णनं नाम सप्तमोऽध्यायः सर्वं जगदम्बार्पणमस्तु। अथ अष्टमोऽध्यायः ब्रह्मा उवाच सर्गो अयं कथितः तात यत्पृष्टो अहं त्वया अधुना गुणानां रूपसंस्थां वै शृणुष्व एकाग्रमनसः सत्वं प्रीत्यात्मकं ज्ञेयं सुखात् प्रीतिसमुद्भवः आर्जवं च तथा सत्यं शौचं श्रद्धा क्षमा धृतिः अनुकंपा तथा लज्जा शांति संतोष एव च एतैः सत्त्वप्रतीतिश्च जायते निश्चला सदा श्वेतवर्णं तथा सत्त्वं धर्मे प्रीतिकरं सदा सत्श्रद्धा उत्पादकं नित्यं असत् श्रद्धा निवारकं सात्विकी राजसी चैव तामसी च तथा अपरा श्रद्धा तु त्रिविधा प्रोक्ता मुनिभिः तत्त्वदर्शिभिः रक्तवर्णं रजः प्रोक्तम् अप्रीतिकरम् अद्भुतम् अप्रीतिः दुःखयोगत्वात् भवति एव सुनिश्चिता प्रद्वेषः अथ तथा द्रोहः मत्सरः स्तम्भ एव च उत्कण्ठा च तथा निद्रा श्रद्धा तत्र च राजसी मानः मदः तथा गर्वः रजसा किल जायते प्रत्येतव्यं रजस्तु एतैः लक्षणैश्च विचक्षणैः कृष्णवर्णं तमः प्रोक्तं मोहनं च विषादकृत् आलस्यं स तथा अज्ञानं निद्रा दैन्यं भयं तथा विवादश्चैव कार्पण्यं कौटिल्यं रोष एव च वैषम्यं वा अतिनास्तिक्यं परदोष अनुदर्शनं प्रत्येतव्यं तमस्तु एतैः लक्षणैः सर्वथा बुधैः तामस्याः श्रद्धया युक्तं परताप उपपादकं सत्वं प्रकाशयितव्यं नियन्तव्यं रजः सथा संहर्तव्यं तमः कामं जनेन शुभमिच्छता अन्योन्य अभिभवात् च एते विरुध्यन्ति परस्परं तथा अन्योन्य आश्रयाः सर्वे न तिष्ठन्ति निराश्रयाः सत्वं न केवलं क्वापि न रजो न तमस्तथा मिलिताश्च सदा सर्वे तेन अन्योन्य आश्रया स्मृताः अन्योन्यमिथुनोच्चैव विस्तारं कथयामि अहं शृणु नारद यज्ञात्वा मुच्यते भवबन्धनात् संदेहो अत्र न कर्तव्यः ज्ञात्वा इत्युक्तं मया वचः ज्ञातं तदनुभूतं यत् परिज्ञातं फले स्थति
श्रवणात् दर्शनाच्चैव सपदि एव महामते संस्कार अनुभवाच्चैव परिज्ञातं न जायते श्रुतं तीर्थं पवित्रं च श्रद्धा उत्पन्ना च राजसी निर्गतः तत्र तीर्थे वै दृष्टं चैव यथा श्रुतं स्नातः तत्र कृतं कृत्यं दत्तं दानं च राजसं स्थितः तत्र कियत्कालं रजोगुणसमावृतः रागद्वेषात् न निर्मुक्तः कामक्रोधसमावृतः पुनरेव गृहं प्राप्तः यथा पूर्वं तथा स्थितः श्रुतं च न अनुभूतं वै तेन तीर्थं मुनीश्वर न प्राप्तं च फलं यस्मात् अश्रुतं विद्धि नारद निष्पापत्वं फलं विद्धि तीर्थस्य मुनिसत्तम कृषेः फलं यथा लोके निष्पन्नान् अस्य भक्षणं पापदेह विकाराः ये कामक्रोधादेह परे लोभः मोहः तथा तृष्णा द्वेषः रागस्तथा मदः असूया ईर्ष्या अक्षमा अशान्तिः पापात् एतानि नारद न निर्गतानि देहात् तावत् पापयुतः नरः कृते तीर्थे यदा एतानि देहात् न निर्गतानि चेत् निष्फलः श्रम एव एकः कर्षकस्य यथा तथा श्रमेण आपीडितं क्षेत्रं कृष्टा भूमिः सुदुर्घटा उत्तम बीजं महार्गं च हिता वृत्तिः उदाहृता अहोरात्रं परिक्लिष्टः रक्षणार्थं फल उत्सुकः काले सुप्तस्तु हेमन्ते वने व्याघ्रादिभिः वृषं भक्षितं शलभैः सर्वं निराशश्च कृतः पुनः तद्वत् तीर्थश्रमः पुत्र कष्टदः न फलप्रदः सत्वं सम् उत्कटं जातं प्रवृद्धं शास्त्रदर्शनात् वैराग्यं तत्फलं जातं तामसार्थेषु नारदः प्रसह्य अभिभवति एव तद्रजः तमसि उभे रजः समुत्कटं जातं प्रवृत्तं लोभयोगतः तत्तथा अभिभवति एव तमः सत्त्वे तथा उभे तमः तथा उत्कटं भूत्वा प्रवृद्धं मोहयोगतः तत्सत्त्वरजसि च उभे संगम्य अभिभवति अपि विस्तरं कथयामि अद्य यथा अभिभवति इति वै सदा सत्वं प्रवृद्धं वै मतिः धर्मे स्थिता तदा न चिन्तयति ब्रह्मा बाह्यार्थं रजस्तम समुद्भवम् अर्थं सत्त्वसमुद्भूतं गृह्णाति च न च अन्यथा अनायासकृतं च अर्थं धर्मं यज्ञं च वाञ्छति सात्विकेषु एव भोगेषु कामं वै कुरुते तदा राजसेषु न मोक्षार्थं तामसेषु पुनः कुतः एवं जित्वा रजपूर्वं ततश्च तमसः जयः सत्वं च केवलं पुत्र तदा भवति निर्मलं यदा रजः प्रवृद्धं वै त्यक्त्वा धर्मान् सनातनान् अन्यथा कुरुते धर्मान् श्रद्धां प्राप्य तु राजसीं राजसात् अर्थसमृद्धिः तथा भोगस्तु राजसः सत्वं विनिर्गतं तेन तमसश्चापि निग्रहः यदा तमः विवृद्धं स्यात् उत्कटं सम्बभूवः तदा वेदेन विश्वासः धर्मशास्त्रे तथैव च श्रद्धां च तामसीं प्राप्य करोति च धन अत्ययं द्रोहं सर्वत्र कुरुते न शान्तिम् अधिगच्छति जित्वा सत्वं रजश्चैव क्रोधनः दुर्मतिः षठः वर्तते कामचारेण भावेषु विततेषु च एकं सत्वं न भवति रजश्च एकं तमस्तथा सह एव आश्रित्य वर्तन्ते गुणाः मिथुनधर्मिणः रजो विना न सत्वं स्यात् रजः सत्वं विना क्वचित् तमो विना न च एव एते वर्तन्ते पुरुषर्षभ तमः ताभ्यां विहीनं तु केवलं न कदाचन सर्वे मिथुनधर्माणः गुणाः कार्य अन्तरेषु वै अन्योन्य संशिताः सर्वे तिष्ठन्ति न वियोजिताः अन्योन्यजनकाः चैव यतः प्रसवधर्मिणः सत्वं कदाचित् च रजः तमसि जनयति उत कदाचित् तु रजः सत्वं तमसि जनयति अपि कदाचित् तमः सत्व रजसि जनयति उभे जनयति एवं अन्योन्यं मृत्पिण्डश्च घटं यथा बुद्धिस्ताः ते गुणाः कामान् बोधयन्ति परस्परं देवदत्त विष्णुमित्र यज्ञदत्त आदयो यथा स्त्री पुरुषश्चैव मिथुनौ च परस्परं तथा गुणाः सम आयान्ति युग्मभावं परस्परं रजसः मिथुने सत्वं सत्वस्य मिथुने रजः उभेते सत्वरजसि तमसः मिथुने विदुः नारद उवाच इति एतत् कथितं पित्रा गुणरूपम् अनुत्तमं श्रुत्वापि एतत् स एव अयं ततो अपृचं पितामहम् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां तृतीयस्कन्धे गुणानां रूपसंस्थानादिवर्णनं नाम अष्टमोऽध्यायः सर्वं जगदम्बार्पणमस्तु।
अथ नवमोऽध्यायः। नारद उवाच गुणानां लक्षणं तात भवता कथितं किल न तृप्तोऽस्मि पिबन्मिष्टं त्वन्मुखात् प्रच्युतं रसम्। गुणानां तु परिज्ञानं यथावत् अनुवर्णय येन अहं परमां शान्तिम् अधिगच्छामि चेतसि। व्यास उवाच इति पृष्टः तु पुत्रेण नारदेन महात्मना। उवाच च जगत्कर्ता रजोगुणसमुद्भवः। ब्रह्मोवाच शृणु नारद वक्ष्यामि गुणानां परिवर्णनं सम्यक् न अहं विजानामि यथा मती वदामि ते। सत्त्वं ते तु केवलं नैव कुत्रापि परिलक्ष्यते मिश्रीभावस्तु तेषां वै मिश्रत्वं प्रतिभाति वै। यथा काचिद् वरानारी सर्वभूषणभूषिता हावभावयुताः कामं भर्तुः प्रीतिकरी भवेत्। माता पित्रोः तथा सा एव बन्धुर्वर्गस्य प्रीतिदा दुःखं मोहं सपत्नीषु जनयति अपि सा एव हि। एवं सत्त्वेन तेन एव स्त्रीत्वम् आपादितेन च रजसः तमसश्चैव जनिता वृत्तिः अन्यथा रजसा स्त्रीकृतेन एव तमसा च तथा पुनः अन्योन्यस्य समायोगात् अन्यथा प्रतिभाति वै। अवस्थानात् स्वभावेषु न वै जाति अन्तराणि च लक्ष्यन्ते विपरीतानि योगात् नारद कुत्रचित्। यथा रूपवती नारी यौवनेन विभूषिता लज्जा माधुर्ययुक्ता च तथा विनयसंयुता कामशास्त्रविधिज्ञा च धर्मशास्त्रे अपि सम्मता भर्तुः प्रीतिकरी भूत्वा सपत्नीनां च दुःखदा मोहदुःखस्वभावस्था सत्त्वस्था इति उच्यते जनैः। तथा सत्त्वं विकुर्वाणम् अन्यभावं विभाति वै। चोरैः उपद्रुतानां हि साधूनां सुखदा भवेत् दुःखा मूढा च दस्यूनां सा एव सेना तथा अगुणा। विपरीतप्रतीतं वै जनयन्ति स्वभावतः। यथा च दुर्दिनं जातं महामेघगण आवृतं विद्युत्स्थनितसंयुक्तं तिमिरेण अवगुण्ठितं सिञ्चत् भूमिं वर्षद्वै तमोरूपम् उदाहृतं। यद् एतत् कर्षकाणां वै तदेव अतीव दुर्दिनं बीज उपस्करयुक्तानां सुखदं भवति उत प्रभवति उत अपृच्छन्न गृहाणां च दुर्भगानां विशेषतः तृणकाष्ठगृहीतानां दुःखदं ग्रहमेदिनां उषितभर्तृकाणां वै मोहदं प्रवदन्ति अपि स्वभावस्था गुणाः सर्वे विपरीता विभान्ति वै। लक्षणानि पुनः तेषां शृणु पुत्र ब्रवीमि अहं। लघुप्रकाशकं सत्त्वं निर्मलं विशदं सदा यदा अङ्गानि लघूनि एव नेत्रादीनि इन्द्रियाणि च निर्मलं च तथा चेतः न गृह्णाति विषयान् न तान् तदा सत्त्वं शरीरे वै मन्तव्यञ्च सम् उत्कटं जृम्भां स्तम्भं च तन्द्रां च चलं चैव रजः पुनः। यथा तद् उत्कटं जातं देहे यस्य च कस्यचित् खलिं मृगयते कर्तुं गन्तुं ग्रामान्तरं तथा चलचित्तश्च सो अत्यर्थं विवादे च उद्यतः तथा गुरुम् आवरणं कामं तमो भवति तद्यथा तदा अङ्गानि गुरूणि आशु प्रभवन्ति आवृतानि च इन्द्रियाणि मनःशून्यं निद्रां नैव अभिवाञ्छति। गुणानां लक्षणानि एवं विज्ञेयानि इह नारद उवाच विभिन्नलक्षणाः प्रोक्ताः पितामह गुणाः त्रयः कथम् एकत्र संस्थाने कार्यं कुर्वन्ति शाश्वतं परस्परं मिलित्वा हि विभिन्नाः शत्रवः किल एकत्रस्थाः कथं कार्यं कुर्वन्ति इति वदस्व मे। ब्रह्मोवाच शृणु पुत्र प्रवक्ष्यामि गुणाः ते दीपवृत्तयः प्रदीपश्च यदा कार्यं प्रकरोति अर्थदर्शनं वर्तिः तैलं यथा अर्चिः च विरुद्धाः च परस्परं विरुद्धं हि तथा तैलम् अग्निना सह सङ्गतं तैलं वर्तिविरोधी एव पावको अपि परस्परम् एकत्रस्थाः पदार्थानां प्रकुर्वन्ति प्रदर्शनम्।
नारद उवाच एवं प्रकृतिजाः प्रोक्ता गुणाः सत्यवती सुत विश्वस्य कारणं ते वै मया पूर्वं यथा श्रुतं। व्यास उवाच इत्युक्तं नारदेन अथ मम सर्वं स विस्तरं गुणानां लक्षणं सर्वं कार्यं चैव विभागशः आराध्या परमाशक्तिः यया सर्वम् इदं तदं सगुणा निर्गुणा चैव कार्यभेदे सदैव हि अकर्ता पुरुषः पूर्णः निरीहः परमः अव्ययः करोति एषा महामाया विश्वं सदसदात्मकं ब्रह्मा विष्णुः तथा रुद्रः सूर्यश्चन्द्रशचीपतिः अश्विनौ वसवः त्वष्टा कुबेरः यादसाम्पतिः वह्नि वायुः तथा पूषा सेनानीश्च विनायकः सर्वे शक्तियुताः शक्ताः कर्तुं कार्याणि स्वानि च अन्यथा ते अपि अशक्ता वै प्रस्पन्दितुम् अनीश्वराः सा चैव कारणं राजन् जगतः परमेश्वरी सम् आराधय तां भूप कुरु यज्ञं जनाधिप पूजनं परया भक्त्या तस्याः एव विधानतः महालक्ष्मीः महाकाली तथा महासरस्वती ईश्वरी सर्वभूतानां सर्वकारणकारणं सर्वकामार्थदा शान्ता सुखसेव्या दया अन्विता नामोच्चरणमात्रेण वाञ्छितार्थफलप्रदा देवैः आराधिता पूर्वं ब्रह्म विष्णुमहेश्वरैः मोक्षकामैश्च विविधैः तापसैः विजितात्मभिः अस्पृष्टम् अपि यन्नाम प्रसङ्गेनापि भाषितं ददाति वाञ्छितान् अर्थान् दुर्लभान् अपि सर्वथा ये ऐ इति भयार्थेन दृष्ट्वा व्याघ्रादिकं वने बिन्दुहीनम् अपि इति उक्तं वाञ्छितं प्रददाति वै तत्र सत्यव्रतस्य एव दृष्टान्तः नृपसत्तम प्रत्यक्ष एव च अस्माकं मुनीनां भावितात्मनां ब्राह्मणानां समाजेषु तस्य उदाहरणं बुधैः कथ्यमानं मया राजन् श्रुतं सर्वं सविस्तरम् अनक्षरः महामूर्खः नाम्ना सत्यव्रतः द्विजः श्रुत्वा अक्षरं कोलमुखात् सम उच्चार्य स्वयं ततः बिन्दुहीनं प्रसंगेन जातः असौ विबुध उत्तमः ये ऐकार उच्चारणा देवी तुष्टा भगवती तदा चकार कविराजं तं दयार्द्रा परमेश्वरी इति श्रीमद्देवी भागवते महापुराणे अष्टादशसाहस्र्यां संहितायां तृतीयस्कन्धे गुणपरिज्ञानवर्णनं नाम नवमोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ दशमोऽध्यायः। जनमेजय उवाच को असौ सत्यव्रतः नाम ब्राह्मणः द्विजसत्तमः कस्मिन् देशे समुत्पन्नः कीदृशश्च वदस्व मे कथं तेन श्रुतः शब्दः कथम् उच्चारितः पुनः सिद्धिश्च कीदृशी जाता तस्य विप्रस्य तत्क्षणात् कथं तुष्टा भवानी सा सर्वज्ञा सर्वसंस्थिता विस्तरेण वदस्व अद्य कथाम् एतां मनोरमां। सूत उवाच इति पृष्टः तथा राज्ञा व्यासः सत्यवती सुतः उवाच परम उदारं वचनं रसवत् शुचि। व्यास उवाच शृणु राजन् प्रवक्ष्यामि कथां पौराणिकीं शुभां श्रुतां मुनिसमाजेषु मया पूर्वं कुरुद्वः। एकदा अहं कुरुश्रेष्ठ कुर्वन् तीर्थाटनं शुचि सम्प्राप्तः नैमिषारण्यं पावनं मुनिसेवितं प्रणम्य अहं मुनीन् सर्वान् स्थितः तत्र वराश्रमे विधिपुत्राः तु यत्र आसन् जीवन्मुक्ता महाव्रताः कथा प्रसंग एव आसीत्। तत्र विप्रसमागमे जमदग्निस्तु पप्रच्छ मुनीन् एवं सभास्थितः। जमदग्निरुवाच सन्देहो अस्ति महाभागाः मम चेतसि तापसाः समाजेषु मुनीनां वै निस्सन्देहः भवामि अहं ब्रह्मा विष्णुस्तथा रुद्रः मघवा वरुणः अनलः कुबेरः पवनः त्वष्टा सेनानीश्च गणाधिपः सूर्य अश्विनौ भगः पूषा निशानातः ग्रहाः तथा आराधनीयतमः को अत्र वाञ्छितार्थफलप्रदः सुखसेव्यश्च सततं च आशुतोषश्च मानदाः। ब्रुवन्तु मुनयः शीघ्रं सर्वज्ञाः संश्रितव्रताः। एवं प्रश्ने कृते तत्र लोमशः वाक्यमब्रवीत् जमदग्नि शृणुष्व एतत् यत् पृष्टं वै त्वया अधुना सेवनीयतमाशक्तिः सर्वेषां शुभमिच्छतां पराप्रकृतिः आद्या च सर्वदा शिवा देवानां जननी सा एव ब्रह्मादीनां महात्मनाम् आदिप्रकृतिमूलं सा संसारपादपस्य च वै स्मृता च उच्चारिता देवी ददाति किल वाञ्छितं सर्वदा एव आर्द्रचित्ता सा वरदानाय सेविता।
इतिहासं प्रवक्ष्यामि शृण्वन्तु मुनयः शुभम् अक्षरोच्चारणात् एव यथा प्राप्तं द्विजेन वै कोसलेषु द्विजः कश्चित् देवदत्त इति विश्रुतः अनपत्यः चकार इष्टिं पुत्राय विधिपूर्वकं तमसा तीरम् आस्थाय कृत्वा मण्डपमुत्तमं द्विजान् आहूय वेदज्ञान् सत्रकर्मविशारदान् कृत्वा वेदीन् विधानेन स्थापयित्वा विभावसून् पुत्रेष्टिं विधिवत् तत्र चकार द्विजसत्तमः ब्रह्माणं कल्पयामास सुहोत्रं मुनिसत्तमम् अध्वर्युं याज्ञवल्क्यं च होतारं च बृहस्पतिं प्रस्तोतारं तथा पैलम् उद्गातारं च गोबिलं सभ्यान् अन्यान् मुनीन् कृत्वा विधिवत् प्रददौ वसु उद्गाता सामगः श्रेष्ठः सप्तस्वरसमन्वितं रथन्तरम् अगायत्तु स्वरितेन समन्वितं तदा अस्य स्वरभङ्गः अभूत् कृते श्वासे मुहुर्मुहुः देवदत्तः चुकोप आशु गोबिलं प्रत्युवाचः मूर्खो असि मुनिमुख्य अद्य स्वरभङ्गः त्वया कृतः काम्यकर्मेण सञ्जाते पुत्रार्थं यजतश्च मे गोपिलस्तु तदा उवाच देवदत्तं सुकोपितः मूर्खः ते भविता पुत्रः षटः शब्दविवर्जितः सर्वप्राणिशरीरे तु श्वास उच्छ्वासः सुदुर्ग्रहः न मे अत्र दूषणं किञ्चित् स्वरभङ्गे महात्मने तत् श्रुत्वा वचनं तस्य गोबिलस्य महात्मनः शापात् भीतः देवदत्तः तम् उवाच अतिदुःखितः कथं क्रुद्धो असि विप्रेन्द्र वृथा मयि निरागसि अक्रोधना हि मुनयः भवन्ति सुखदाः सदा स्वल्पे अपराधे विप्रेन्द्र कथं शप्तः त्वया हि अहम् अपुत्रः अहं सुतप्तः प्राक् तापयुक्तः पुनः कृतः मूर्खपुत्राद् अपुत्रत्वं वरं वेदविदः विदुः तथापि ब्राह्मणः मूर्खः सर्वेषां निन्द्य एव हि पशुवत् शूद्रवच्चैव न योग्यः सर्वकर्मसु किं करोमि इह मूर्खेण पुत्रेण द्विजसत्तम यथा शूद्रः तथा मूर्खः ब्राह्मणः न अत्र संशयः न पूजार्हः न दानार्हः निन्द्यश्च सर्वकर्मसु देशे वै वसमानश्च ब्राह्मणः वेदवर्जितः करदः शूद्रवच्चैव मन्तव्यः स च भूभुजा न आसने पितृकार्येषु देवकार्येषु स द्विजः मूर्खः सम् उपवेश्यश्च कार्यस्य फलमिच्छता राज्ञः शूद्रसमः ज्ञेयः न योज्यः सर्वकर्मसु कर्षकः तु द्विजः कार्यः ब्राह्मणः वेदवर्जितः विना विप्रेण कर्तव्यं श्राद्धं कुशच्छटेन वै न तु विप्रेण मूर्खेण श्राद्धं कार्यं कदाचन आहारात् अधिकं च अन्नं न दातव्यम् अपण्डिते दाता नरकमाप्नोति गृहीता तु विशेषतः दिग्राज्यं तस्य राज्ञः वै यस्य देशे अबुधा जनाः पूज्यन्ते ब्राह्मणाः मूर्खाः दानमानादिकैः अपि आसने पूजने दाने यत्र भेदः न च अणु अपि मूर्खपण्डितयोः भेदः ज्ञातव्यः विबुधेन वै मूर्खा यत्र सुगर्विष्ठाः दानमानपरिग्रहैः तस्मिन् देशे न वस्तव्यं पण्डितेन कथञ्चन असताम् उपकाराय दुर्जनानां विभूतयः पिचुमन्दः फलाढ्यो अपि काकैः एव उपभुज्यते भुक्त्वा अन्नं वेदवित् विप्रः वेदाभ्यासं करोति वै क्रीडन्ति पूर्वजाः तस्य स्वर्गे प्रमुदिताः किल गोबिल अतः किमुक्तं वै त्वया वेदवित् उत्तम संसारे मूर्खपुत्रत्वं मरणात् अधिगर्हितं कृपां कुरु महाभाग शापस्य अनुग्रहं प्रति दीन उद्धारणशक्तो असि पतामि तव पादयोः लोमश उवाच इत्युक्त्वा देवदत्तः तु पतितः तस्य पादयोः स्तुवन् दीनहृत् अत्यर्थं कृपणः स अश्रुलोचनः गोपिलस्तु तदा तत्र दृष्ट्वा तं दीनचेतसं क्षणकोपा महान्तः वै प्रापिष्टाः कल्पकोपनाः
क्षणकोपाः महान्तः वै पापिष्टाः कल्पकोपनाः जलं स्वभावतः शीतं पावक आतपयोगतः उष्णं भवति तत्शीघ्रं तद्विना शिशिरं भवेत् दयावान् गोबिलः तु आह देवदत्तं सुदुःखितं मूर्खः भूत्वा सुतः ते वै विद्वान् अपि भविष्यति इति दत्तवरः सो अथ मुदितः अभूत् द्विजर्षभः इष्टिं समाप्य विप्रान् वै विससर्ज यथाविधि कालेन कियता तस्य भार्या रूपवती सती गर्भं ददार काले सा रोहिणी समा गर्भादानादिकं कर्म चकार विधिवद्विजः पुंसवनविधानं च शृङ्गारकरणं तथा सीमन्त उन्नयनं चैव कृतं वेदविधानतः ददौ दानानि मुदितः मत्वा इष्टिं सफलं तदा शुभे अन्हि सुशुभे पुत्रं रोहिणीयुते दिने लग्ने शुभे अत्यर्थं जातकर्मचकारसः पुत्रदर्शनकं कृत्वा नामकर्म चकारः उतथ्य इति पुत्रस्य कृतं नाम पुराविदा स च अष्टमे तदा वर्षे शुभे वै शुभवासरे तस्य उपनयनं कर्म चकार विधिवत्पिता वेदम् अध्यापयामास गुरुः तं वै व्रते स्थितं न उच्चचार तथा उतत्यः संस्थितः मुग्धवत् तदा बहुधा पाठितः पित्रा न ददार मतिं षटः मूढवत् तिष्ठते अत्यर्थं तं शुशोच पिता तदा एवं कुर्वन् सदा अभ्यासं जातः 12 वार्षिकः न वेद विधिवत् कर्तुं संध्यावन्दनकं विधिं मूर्खः अभूतिधि लोकेषु गता वार्ता अतिविस्तरा ब्राह्मणेषु च सर्वेषु तापसेषु इतरेषु च जहासलोकः तं विप्रं यत्र तत्र गतं वने पिता माता निनिन्द अथ मूर्खं तम् अधिभत्सयन् निन्दितः अथ जनैः कामं पितृभ्याम् अथ बान्धवैः वैराग्यम् अगमत् विप्रः जगाम वनमपि असौ अन्धः वरः तथा पङ्गुः न मूर्खः तु वरः सुतः इत्युक्तः असौ पितृभ्यां वै विवेश काननं प्रति गङ्गातीरे शुभे स्थाने कृत्वा उटजम् अनुत्तमं वन्यां वृत्तिं च सङ्कल्प्य स्थितः तत्र समाहितः नियमं च परं कृत्वा न असत्यं प्रब्रवीमि अहं स्थितः तत्र आश्रमे रम्ये ब्रह्मचर्यव्रतो हि सः इति श्रीमद् देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां तृतीयस्कन्धे सत्यव्रत आख्यानवर्णनं नाम 10मोऽध्यायः। सर्वं जगदम्बार्पणमस्तु।